श्री सुदर्शन षड्गम्। सहस्रादित्यसङ्काशम् सहस्रवदनं प्रभुम् सहस्रदं सहस्रारम् प्रपद्येऽहं सुदर्शनम्। हसन्तं हारकेयूर मुकुटाङ्गदभूषणम् भूषणैर्भूषिततनुम् प्रपद्येऽहं सुदर्शनम्। स्राकारसहितं मन्त्रम् पठन्तं शत्रुनिग्रहम् सर्वरोगप्रशमनम् प्रपद्येऽहं सुदर्शनम्। रणकिङ्किणिजालेन राक्षसघ्नं महाद्भुतम् व्याप्तकेशं विरूपाक्षम् प्रपद्येऽहं सुदर्शनम्। हुङ्कारभैरवं भीमं प्रणातार्तिहरं प्रभुम् सर्वपापप्रशमनं प्रपद्येऽहं सुदर्शनम्। अन्तमुनिर्देश्यं महामन्त्रेण संयुतं शुभं प्रसन्नवदनं प्रपद्येऽहं सुदर्शनम्। एतैः षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोति सर्वात्मा सर्वत्र विजयी भवेत्। श्रीसुदर्शन षड्गं सम्पूर्णम्।